राधे राधे। मित्राणि, यदि कदापि मुम्बैनगरे आगच्छन्ति चेत् अवश्यमेव अत्र स्थानम् आगच्छन्तु इति मम अनुरोधः। कथं बहु सुन्दरं स्थानमस्ति। स्थानस्य नाम एलिफेण्टा केव्स् अर्थात् गुहा। परन्तु एषा गुहा समुद्रस्य उपरि अस्ति। कथम् अत्र आगमनं? सर्वे एकं कार्यं कुर्वन्तु। इण्डिया गेट् अस्ति, ततः नौकायानेन सर्वे अत्र आगन्तुं शक्नुवन्ति। नौकामध्ये बहु आनन्देन सुखेन सर्वे आगच्छन्तु। ततः परम् अत्र सुन्दरं स्थानं पश्यन्तु। मह्यं बहु रोचते, तर्हि अहं सर्वेषां कृते दर्शयामि, वदामि आगच्छन्तु। अस्तु मित्राणि, गुहामध्ये अस्मि, तर्हि अन्धकारः अपि वर्तते। शिलाखण्डस्य कर्तनं कृत्वा एषा गुहा अत्र अस्ति। एतस्याः गुहायाः निर्माणं भवति। नमो नमः।